Spine straight. Close your eyes. Take a deep breath in. Exhale. Take a deep breath in and exhale. Take a deep breath in. Hold up there. Oh. Oh. श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। समस्त जन कल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Ramayana session. We are in Balakanda, on the verge to finish. We have got just another 12 sargas to go and we would complete our first canto. We are in the 65th, 64 we have completed, 65th we have to start. We'll try to complete as many as possible, as fast as possible, so that we feel that, one kanda is over, so let's see, to 2026 we can aim to complete as much as we can. Let us go ahead. Those who want to volunteer, raise hands. Veritama. Start with him. Panchashashtitama Sarga, what is happening in this? On Vishwamitra not ceasing from his austerities, even on his being conferred the title of Brahmashri by Brahma, Vasishtha, as by urged by God, recognizes it, and here ends the narration of Shatananda. Having worshipped Vishwamitra, King Janaka then returns to his palace. So let's see in that story what's happening. Atha haimavatim Rama अथ हैमवतीं राम दिशं त्यक्त्वा महामुनिः दिशं त्यक्त्वा महामुनिः पूर्वान् दिशमनुप्राप्य दिशमनुप्राप्य तपस्तेपे सुदारुणम् तपस्तेपे सुदारुणम् मौनं वर्षसहस्रस्य मौनं वर्षसहस्रस्य कृत्वा व्रतमनुत्तमम् कृत्वा व्रतमनुत्तमम् चकारा प्रतिमं राम चकारा प्रतिमौ राम तपः परमदुष्करम् पूर्णे वर्षसहस्रे तु काष्ठं भूतं महामुनिम् सारी पूर्णे वर्षसहस्रे तु काष्ठभूतं महामुनिम्
काष्ठभूतं महामुनिम् विघ्नैर्बहुभिराधूतम् विघ्नैर्बहुभिराधूतम् क्रोधो नान्तरमाविशत् क्रोधोऽनान्तरमाविशत् सकृत्वा निश्चयं राम सकृत्वा निश्चयो राम तप आतिष्ठताव्ययम् हरि ओम् तप आतिष्ठता व्ययम् तस्य वर्षसहस्रस्य तप आतिष्ठ्य वर्षसहस्रस्य व्रते पूर्णे महाव्रतः व्रते पूर्णे महाव्रतः भोक्तुमारब्धवानन्दम् भोक्तुमारब्धवानन्दम् तस्मिन् काले रघूत्तम तस्मिन् काले रघूत्तम इन्द्रो इन्द्रो द्विजातिभूत इन्द्रो द्विजातिर्भूत्वा तम् इन्द्रो द्विजातिर्भूत्वा तम् सिद्धमन्नमयाचत सिद्धमन्नमयाचत These five. अथ हैमवती राम दिशं त्यक्त्वा महामुनिः पूर्वान् दिशमनुप्राप्य तपस्तेपे सुदारुणम् मौनं वर्षसहस्रस्य कृत्वा व्रतमनुत्तमम् चकारा प्रतिमौ राम तपः परमदुष्करम् पूर्णे वर्षसहस्रे तु काष्ठभूतं महामुनिम् विघ्नैर्बहुभिराधूतम् क्रोधो नान्तरमाविशत् सकृत्वा निश्चयं राम तप आतिष्ठता व्ययम् तस्य वर्षसहस्रस्य व्रते पूर्णे महाव्रतः भोक्तुमारब्धवानन्दम् तस्मिन् काले रघुत्तम इन्द्रो द्विजातिर्भूत्वा तम् सिद्धमन्नमयाचत. Leaving the northern quarter in which stand the Himalayas, Vishwamitra, the eminent sage, now sought the eastern quarter and began to practice most severe austerities again. Undertaking the supreme vow of rigid silence, extending over a period of 1,000 years, O Rama, he embarked on a course of austerities which was most difficult to prosecute and had no parallel. Even at the end of full 1,000 years, anger did not overpower the great sage, who remained stiff as wood, not even making any signs or gestures, even though he was in the meantime buffeted by many obstacles, for he had embarked on this course of austerities after making an unalterable resolution, O Rama. On his vow of prosecuting the austerities for 1,000 years being completed, Vishwamitra, who had taken that great vow, proceeded to take his food. Appearing at the nick of time in the guise of a Brahmana, O son of Raghu, Indra begged of him the cooked food that had been served before him. अथ हैमवतीं राम दिशं त्यक्त्वा महामुनिः पूर्वान् दिशमनुप्राप्य तपस्तेपे सुदारुणम् मौनं वर्षसहस्रस्य कृत्वा व्रतमनुत्तमम् चकारा प्रतिमं राम तपः परमदुष्करम् पूर्णे वर्षसहस्रे तु काष्ठभूतं महामुनिम् विघ्नैर्बहुभिराधूतम् क्रोधो नान्तरमाविशत् सकृत्वा निश्चयं राम तप आतिष्ठता व्ययम् तस्य वर्षसहस्रस्य व्रते पूर्णे महाव्रतः भोक्तुमारब्धवानन्दम् तस्मिन् काले रघूत्तम इन्द्रो द्विजातिर्भूत्वा तम् सिद्धमन्नमयाचत. नेक्स्ट. तस्मै दत्त्वा तदा सिद्धम् तस्मै दत्त्वा तदा सिद्धम्
सर्वं विप्राय निश्चितः सर्वं विप्राय निश्चितः निःशेषितेन्ने भगवान् निःशेषितेन्ने भगवान् भगवान् अभुक्त्वैव महातपाः अभुक्त्वैव महातपाः न किञ्चिदवदद्विप्रम् न किञ्चिदवदद्विप्रम् मौनव्रतमुपास्थितः मौनव्रतमुपास्थितः तथैवासीत् पुनर्मौनम् तथैवासीत् पुनर्मौनम् अनुच्छ्वासञ्चकारः अनुच्छ्वासं चकारः अथ वर्षसहस्रम् च अथ वर्षसहस्रं च नोच्छ्वसन् मुनिपुङ्गवः नोच्छ्वसन् मुनिपुङ्गवः स्यानुच्छ्वसमानस्य तस्यानुच्छ्वसमानस्य मूर्ध्नि धूमो व्यजायत मूर्ध्नि धूमो व्यजायत त्रैलोक्यं येन सम्भ्रान्तम् त्रैलोक्यं येन सम्भ्रान्तम् इस् नाट् द वर्ड् त्रैलोक्यं येन सम्भ्रान्तमातापितमिवाभवत् त्रैलोक्यं येन सम्भ्रान्ता माता पिता त्रैलोक्यं येन सम्भ्रान्त माता पितमिवाभवत् तो देवर्षि गन्धर्वाः ततो देवर्षि गन्धर्वाः पन्नगोरगराक्षसाः पन्नगोरगराक्षसाः मोहितास्तपसा तस्य मोहितास्तपसा तस्य तेजसा मन्दरश्मयः तेजसा मन्दरश्मयः कश्मलोपहताः सर्वे कश्मलोपहताः सर्वे पितामहमथा ब्रुवन् पितामहमथा ब्रुवन् Hmm. तस्मै दत्त्वा तदा सिद्धम् सर्वं विप्राय निश्चितः निःशेषितेन्ने भगवान् अभुक्त्वैव महतपाः न किञ्चिदवदद्विप्रम् मौनव्रतमुपास्थितः तथैवासीत् पुनर्मौनम् अनुच्छ्वासं चकारः अथ वर्षसहस्रं च नोच्छ्वसन् मुनिपुङ्गवः तस्यानुच्छ्वसमानस्य मूर्ध्नि धूमो व्यजायत त्रैलोक्यं येन सम्भ्रान्त माता पितमिवाभवत् ततो देवर्षि गन्धर्व पन्नगोरगराक्षसाः मोहितास्तपसा तस्य तेजसा मन्दरश्मयः कश्मलोपहताः सर्वे पितामहमथा ब्रुवन्. Having unhesitatingly given all the cooked food to the Brahmana and remaining without food, the whole stock having been exhausted, the great ascetic, possessed as he was of extraordinary power, did not speak a word to the Brahmana, firm as he was in his vow of silence. He became silent once more, even as before, and also suspended his breath, so the tradition goes. Vishwamitra, the foremost of ascetics, did not resume his respiration for another 1,000 years. While he kept his respiration suspended, there issued from his head a smoke by which all the three worlds were thrown into confusion and felt heated, as it were. Bewildered by his ascesis and overshadowed by his glory, nay, stricken with agony, all the gods, rishis, and Gandharvas, as well as the Nagas, serpents, and augurs, thereupon sought the presence of and prayed to Brahma, the Creator, as follows.
तस्मै दत्त्वा तदा सिद्धं सर्वं विप्राय निश्चितः निःशेषितेन्ने भगवान् अभुक्त्वैव महातपाः न किञ्चिदवदद्विप्रं मौनव्रतमुपास्थितः तथैवासीत् पुनर्मौनम् अनुच्छ्वासं चकारः अथ वर्षसहस्रं च नोच्छ्वसन्मुनिपुङ्गवः तस्यानुच्छ्वसमानस्य मूर्तिधूमो व्यजायत त्रैलोक्यं येन सम्भ्रान्तमातापितमिवाभवत् ततो देवर्षि गन्धर्वाः पम्नगोरगराक्षसाः मोहितास्तपसा तस्य तेजसा मन्दरश्मयः कश्मलोपहताः सर्वे पितामहमथाब्रुवन्. Next three and then बहुभिः कारणैर्देव बहुभिः कारणैर्देव विश्वामित्रो महामुनिः विश्वामित्रो महामुनिः लोभितः क्रोधितश्चैव लोभितः क्रोधितश्चैव तपसा चाभिवर्धते तपसा चाभिवर्धते न ह्यस्य वृजिनं किञ्चित् न ह्यस्य वृजिनं किञ्चित् दृश्यते सूक्ष्ममप्युत दृश्यते सूक्ष्ममप्युत न दीयते यदि त्वस्य न दीयते यदि तस्य मनसा यदभीप्सितम् मनसा यदभीप्सितम् विनाशयति त्रैलोक्यम् विनाशयति त्रैलोक्यम् तपसा सचराचरम् तपसा सचराचरम् व्याकुलाश्च दिशः सर्वाः व्याकुलाश्च दिशः सर्वाः न च किञ्चित् प्रकाशते न च किञ्चित् प्रकाशते बहुभिः कारणैर्देव विश्वामित्रो महामुनिः लोभितः क्रोधितश्चैव तपसा चाभिवर्धते न ह्यस्य वृजिनं किञ्चित् दृश्यते सूक्ष्ममप्युत न दीप्यते यदि त्वस्य दीयते न दीयते यदि तस्य मनसा यदभीप्सितं विनाशयति त्रैलोक्यं तपसा सचराचरम् व्याकुलाश्च दिशः सर्वाः न च किञ्चित् प्रकाशते. Thank you, Lalitama. The time is there in the second round. Let's see how. Though tempted and provoked to anger through many causes, O Lord, the great sage Vishwamitra is rising more and more by virtue of his asceticism. Not even a minute flaw of any description can be seen in him. If, however, that which is keenly sought after by his mind is not granted to him, he is sure to destroy all the three worlds, including the animate and inanimate creation, by the fire of his ascesis. Nay, all the quarters are enveloped in darkness. Nothing is clearly visible. Bahubhe karanairdeva Vishwamitro Mahamunihi Lobhitah Krodhitashchaiva Tapasa Chadhivardhate Nahyasya Vrajinam Kinchit Drishyate Sukshmamapyuta Nadiyate Yaditvasya Manasa Yadabhipsitam Vinashayati Trailokyam Tapasa Sacharacharam Vyakulascha Dishas Sarvaha Nacha Kinchit Prakashate. Sajidji, for next 13 verses. सागराः क्षुभिताः सर्वे सागराः क्षुभिताः सर्वे विशीर्यन्ते च पर्वताः विशीर्यन्ते च पर्वताः प्रकम्पते च वसुधा प्रकम्पते च वसुधा वायुर्वातीह सङ्कुलः
वायुर्वातीह सङ्कुलः ब्रह्मन्न प्रतिजानीमः ब्रह्मन्न प्रतिजानीमः नास्तिको जायते जनः नास्तिको जायते जनः सम्मूढमिव त्रैलोक्यम् सम्मूढमिव त्रैलोक्यम् इव त्रैलोक्य द्वित्वा सम्मूढमिव त्रैलोक्यम् इव त्रैव इस् अ द्वित्वा सम्प्रक्षुभितमानसम् सम्प्रक्षुभितमानसम् भास्करो निष्प्रभश्चैव भास्करो निष्प्रभश्चैव महर्षेस्तस्य तेजसा महर्षेस्तस्य तेजसा भिन्न कुरुते यावत् बुद्धिन्न कुरुते यावत् say Nashe Ashe Deva Maha Nashe Deva. So we'll keep it together. That Sandhi, I'll have to check. Buddhinna kurute yavannashe deva mahamunihi. बुद्धिन्न कुरुते यावन्नाशे देवमहामुनिः सागराः क्षुभिताः सर्वे विशीर्यन्ते च पर्वताः प्रकम्पते च वसुधा वायुर्वातीह सङ्कुलः ब्रह्मन्न प्रतिजानीमः नास्तिको जायते जनः सम्मूढमिव त्रैलोक्यं सम्प्रक्षुभितमानसम् भास्करो निष्प्रभश्चैव महर्षेस्तस्य तेजसा बुद्धिन्न कुरुते यावन्नाशे देवमहामुनिः Sandhi, and see. तावत् प्रसादो भगवन् तावत् प्रसादो भगवन् अग्निरूपो महाद्युतिः अग्निरूपो महाद्युतिः कालाग्निना यथा पूर्वम् कालाग्निना यथा पूर्वम् त्रैलोक्यं दह्यतेऽखिलम् त्रैलोक्यं दह्यतेऽखिलम् देवराज्यं चिकीर्षेत देवरा दीयतामस्य यन्मनः दीयतामस्य यन्मनः ततः सुरगणाः सर्वे ततः सुरगणाः सर्वे पितामहपुरोगमाः पितामहपुरोगमाः विश्वामित्रं महात्मानं विश्वामित्रं महात्मानं वाक्यं मधुरमब्रुवन् वाक्यं मधुरमब्रुवन् ब्रह्मर्षे स्वागतं तेस्तु ब्रह्मर्षे स्वागतं तेस्तु तपसा स्म सुतोषिताः तपसा स्म सुतोषिताः तावत् प्रसादो भगवन् अग्निरूपो महाद्युतिः कालाग्निना यथा पूर्वं त्रैलोक्यं दह्यतेऽखिलं देवराजं चिकीर्षेत दीयतामस्य यन्मनः ततः सुरगणाः सर्वे पितामहपुरोगमाः विश्वामित्रं महात्मानं वाक्यं मधुरमब्रुवन्
ब्रह्मर्षे स्वागतं तेस्तु तपसा स्म सुतोषिताः From that Sagara, we have to stand Sagara Kshubhita. All the oceans are turbulent and mountains are being riven. The earth is quaking and the wind is blowing violently at this time. We are at a loss to discover its remedy, O holy sir. Like unbelievers, people are giving up their sacred duties. With their mind deeply agitated, all the three worlds are puzzled. Nay, the sun stands totally eclipsed by the glory of that Rishi. The great sage Vishwamitra, who is fire personified, endowed as he is with unique splendor, O venerable sir, deserves to be propitiated before he sets his mind on wholesale destruction. Even as all the three worlds are consumed by the fire of universal destruction in the past, at the time of universal dissolution, this may likewise be burnt by him. Therefore, let that very boon which vouchsafed to him, on which his mind is set, even if he seeks to rule over the gods. Thereupon, all the hosts of gods with Brahma, the progenitor of the entire creation, at their head call on and address the following sweet words to the high soul Vishwamitra. Hail to you, O Brahmana Rishi. We are highly pleased with your asceticism. सागराः क्षुभिताः सर्वे विशीर्यन्ते च पर्वताः प्रकम्पते च वसुधा वायुर्वातीह सङ्कुलः ब्रह्मन्न प्रतिजानीमः नास्तिको जायते जनः सम्मूढमिव त्रैलोक्यं सम्प्रक्षुभितमानसम् भास्करो निष्प्रभश्चैव महर्षेस्तस्य तेजसा बुद्धिं न कुरुते यावन् बुद्धिं न कुरुते यावत् बुद्धिं न कुरुते यावत् check this and this is still hurting. Buddhinna Kuru. All the Sandhi names and all we know that Namudagama Sandhi and all. But Nashe or Ashe, Asha is directions. Asha is, you know, I don't know how to relate that meaning. There I stuck. So there is some, for a simple thing sometimes. बुद्धिन्न कुरुते यावन्नाशे देव महामुनिः तावत् प्रसादो भगवन् अग्निरूपो महाद्युतिः कालाग्निना यथा पूर्वं त्रैलोक्यं दह्यतेऽखिलम् देवराजं चिकीर्षेत दीयतामस्य यन्मनः ततः सुरगणाः सर्वे पितामह पुरोगमाः विश्वामित्रं महात्मानं वाक्यं मधुरमब्रुवन् ब्रह्मर्षे स्वागतं तेस्तु तपसा स्म सुतोषिताः ब्राह्मण्यं तपसोग्रेण प्राप्तवानसि कौशिक दीर्घमायुश्च ते ब्रह्मन् ददामि समरुद्गणः स्वस्ति प्राप्नुहि भद्रन्ते गच्छ सौम्य यथा सुखम् पितामहवच श्रुत्वा सर्वेषां त्रिदिवौकसां कृत्वा प्रणामं मुदितः
कृत्वा प्रणामं मुदितः व्याजहार महामुनिः। व्याजहार महामुनिः। ब्राह्मण्यं यदि मे प्राप्तम् ब्राह्मण्यं यदि मे प्राप्तं दीर्घमायुस्तथैव च दीर्घमायुस्तथैव च ओङ्कारोऽथवा षट्कारः ओङ्कारोऽथवा षट्कारः वेदाश्च वरयन्तु माम्। वेदाश्च वरयन्तु माम्। तत्र वेदविदां श्रेष्ठः क्षत्रवेदविदां श्रेष्ठः ब्रह्मवेदविदामपि ब्रह्मवेदविदामपि ब्रह्मपुत्रो वसिष्ठो मा ब्रह्मपुत्रो वसिष्ठो माम् एवं वदतु देवताः। एवं वदतु देवताः। यद्येवं परमः कामः यद्येवं परमः कामः कृतो यान्तु सुरर्षभाः। कृतो यान्तु सुरर्षभाः। स्वस्ति प्राप्नुहि भद्रन्ते गच्छ सौम्य यथा सुखं पितामहवचः श्रुत्वा सर्वेषां त्रिदिवौकसां कृत्वा प्रणामं मुदितः व्याजहार महामुनिः ब्राह्मण्यं यदि मे प्राप्तं दीर्घमायुस्तथैव च ओङ्कारोऽथवा षट्कारः वेदाश्च वरयन्तु मां क्षत्रवेदविदां श्रेष्ठः ब्रह्मवेदविदामपि ब्रह्मपुत्रो वसिष्ठो माम् एवं वदतु देवताः। यद्येवं परमः कामः कृतो यान्तु सुरर्षभाः। Enjoy the blessedness and depart according to your pleasure. May good betide you. Pleased to hear the benediction of Brahma and offering salutation to all the gods, denizens of heaven. The great sage Vishwamitra said, if Brahmanhood as well as long life has been secured by me, let the mystic syllable Om, the key to self-knowledge, the sacred word Vashat, which is used after the name of the deity to whom an oblation is made at a sacrifice, while pouring an oblation into the sacrificial fire, and the Vedas, which furnish us with details of self-knowledge as well as of ritual acts, seek me of their own accord. Let Vasishtha, a mind-born son of Brahma, the creator, the foremost among the masters of the science of archery, etc., the sciences mastered by the Kshatriyas, as well as of those mastered by Brahmanas, that is, the four Vedas, including the Upanishads, that treat the Brahma, the infinite. Call me as such a Brahmana, O gods. If this supreme desire of mine is granted by you, depart then, O jewel among gods. स्वस्ति प्राप्नुहि भद्रन्ते गच्छ सौम्य यथा सुखम् पितामहवचः श्रुत्वा सर्वेषां त्रिदिवौकसां कृत्वा प्रणामं मुदितः व्याजहार महामुनिः ब्राह्मण्यं यदि मे प्राप्तं दीर्घमायुस्तथैव च ओङ्कारोऽथवा षट्कारः वेदाश्च वरयन्तु मां क्षत्रवेदविदां श्रेष्ठः ब्रह्मवेदविदामपि ब्रह्मपुत्रो वसिष्ठो माम् एवं वदतु देवताः। यद्येवं परमः कामः कृतो यान्तु सुरर्षभाः. Next three verses. ततः प्रसादितो देवैः ततः प्रसादितो देवैः वसिष्ठो जपतां वरः वसिष्ठो जपतां वरः सख्यञ्चकार ब्रह्मर्षिः सख्यञ्चकार ब्रह्मर्षिः सख्यञ्चकार ब्रह्मर्षिः सख्यञ्चकार ब्रह्मर्षिः एवमस्त्विति चाब्रवीत् एवमस्त्विति चाब्रवीत्
ब्रह्मर्षिस्त्वन्न सन्देहः ब्रह्मर्षिस्त्वन्न सन्देहः सर्वं सम्पद्यते तव सर्वं सम्पद्यते तव इत्युक्त्वा देवताश्चापि इत्युक्त्वा देवताश्चापि सर्वा जग्मुर्यथागतम् सर्वा जग्मुर्यथागतम् जग्मुर् न जग्म्युर् सर्वा जग्मुर्यथागतम् विश्वामित्रोऽपि धर्मात्मा विश्वामित्रोऽपि धर्मात्मा लब्ध्वा ब्राह्मण्यमुत्तमम् लब्ध्वा ब्राह्मण्यमुत्तमम् पूजयामास ब्रह्मर्षिम् पूजयामास ब्रह्मर्षिम् मास ब्रह्म पूजयामास ब्रह्मर्षिम् वसिष्ठम् जपतां वरम् वसिष्ठं जपतां वरम् ततः प्रसादितो देवैः वसिष्ठो जपतां वरः सख्यं चकार ब्रह्मर्षिः एवमस्त्वीति चाब्रवीत् ब्रह्मर्षिस्त्वन्न सन्देहः सर्वं सम्पद्यते तव इत्युक्त्वा देवताश्चापि सर्वा जग्मुर्यथागतम् विश्वामित्रोऽपि धर्मात्मा लब्ध्वा ब्राह्मण्यमुत्तमम् पूजयामास ब्रह्मर्षिं वसिष्ठं जपतां वरम् Listen, Chinchi. Conciliated by the gods, Vasishtha, Brahmana sage, the foremost among the ascetics, thereupon made friends with Vishwamitra and said, Amen. You are a Brahmana seer, no doubt. Every desire of yours stands fulfilled. Saying so, the gods too returned, each to his own abode in heaven, as they had come. Having attained the highest status of a Brahmana, the pious Vishwamitra too paid his homage to Vasishtha, a Brahmana sage and the most foremost among ascetics. Brahmarshitvam na sandehaha sarvam sampatyate tava ityuktva devataschapi sarva jagmuryatagatam Vishwamitropi dharmatma labdhva brahmanyam uttamam पूजयामास ब्रह्मर्षिं वसिष्ठं जपतां वरम्. Radha Krishnan ji. कृतकामो महीं सर्वां कृतकामो महीं सर्वां चचार तपसि स्थितः चचार तपसि स्थितः एवं त्वनेन ब्राह्मण्यम् एवं त्वनेन ब्राह्मण्यम् ब्राह्मणत्वा एवं त्वनेन ब्राह्मण्यम् प्राप्तं राममहात्मना प्राप्तं राममहात्मना एष राममुनिश्रेष्ठ एष राममुनिश्रेष्ठः एष राममुनिश्रेष्ठः एष राममुनिश्रेष्ठः एष विग्रहवांस्तपः एष विग्रहवांस्तपः एष धर्मः परो नित्यम् एष धर्मः परो नित्यम् वीर्यस्यैष परायणम् वीर्यस्यैष परायणम् एवमुक्त्वा महातेजा एवमुक्त्वा महातेजा विररामद्विजोत्तमः विररामद्विजोत्तमः ततानन्दवच श्रुत्वा तदानन्तवचः श्रुत्वा रामलक्ष्मणसन्निधौ रामलक्ष्मणसन्निधौ जनकः प्राञ्जलिर्वाक्यम् जनकः प्राञ्जलिर्वाक्यम् उवाच कुशिकात्मजम् उवाच कुशिकात्मजम्
धन्योऽस्म्यनुगृहीतोऽस्मि धन्योऽस्म्यनुगृहीतोऽस्मि यस्य मे मुनिपुङ्गव यस्य मे मुनिपुङ्गव यज्ञङ्काकुत्स्थसहितः यज्ञङ्कागुस्थः सहितः प्राप्तवानसि कौशिक प्राप्तवानसि कौशिक पावितोऽहं त्वया ब्रह्मन् पावितोऽहं त्वया ब्रह्मन् दर्शनेन महामुने दर्शनेन महामुने These five. Yeah. कृतकामो महीं सर्वां चचार तपसि स्थितः एवं त्वनेन ब्राह्मण्यं प्राप्तं राममहात्मना एष राममुनिश्रेष्ठः एष विग्रहवांस्तपः एष धर्मः परो नित्यं वीर्यस्यैष परायणम् एवमुक्त्वा महातेजा विररामद्विजोत्तमः सदानन्तवचः श्रुत्वा रामलक्ष्मणसन्निधौ जनकः प्राञ्जलिर्वाक्यम् उवाच कुशिकात्मजम् धन्योऽस्म्यानुगृहीतोऽस्मि यस्य मे मुनिपुङ्गव यज्ञङ्कागुत्ससहितः प्राप्तवानसि कौशिक यावितोऽहं त्वया ब्रह्मन् दर्शनेन महामुने Pavitu. Having realized his ambition of being recognized as Brahmana and remaining Brahmana only is written because Na is having the dot. Brahman, I call it. And remaining devoted to his austerities, he traversed the entire globe. In this way, O Rama, was Brahmanhood actually attained in this very birth without changing his body by the high-minded Vishwamitra. He is the foremost among sages, O Rama. He is asceticism incarnate. He is supreme virtue personified. Nay, he is the highest and the perennial abode of prowess. Saying so, the highly glorious Shatananda, the foremost among the Brahmanas, became silent. Hearing the narration of Shatananda, King Janaka spoke to Vishwamitra, son of Kushika, with folded hands in the presence of Sri Ram and Lakshman, as follows. I am blessed and stand beholden to you, O jewel among sages, in that you have paid a visit to my sacrifice, along with Sri Ram and Lakshman, the true sons of Kakutstha. O son of Kushika, I stand hallowed, O holy Brahmana, by your side, O great sage. कृतकामो महीं सर्वां चचार तपसि स्थितः एवं त्वनेन ब्राह्मण्यं प्राप्तं राममहात्मना एष राममुनिश्रेष्ठः एष विग्रहवांस्तपः एष धर्मः परो नित्यं वीर्यस्यैष परायणम् एवमुक्त्वा महातेजा विररामद्विजोत्तमः शतानन्दवचः श्रुत्वा रामलक्ष्मणसन्निधौ जनकः प्राञ्जलिर्वाक्यम् उवाच कुशिकात्मजम् धन्योऽस्म्यनुगृहीतोऽस्मि यस्य मे मुनिपुङ्गव यज्ञङ्काकुत्स्थसहितः प्राप्तवानसि कौशिक पावितोऽहं त्वया ब्रह्मन् दर्शनेन महामुने गुणा बहुविधाः प्राप्ताः गुणा बहुविधा प्राप्ताः तव सन्दर्शनान्मया तव सन्दर्शनान्मया विस्तरेण च वै ब्रह्मन् विस्तरेण च वै ब्रह्मन् कीर्त्यमानं महत्तपः कीर्त्यमानं महत्तपः
श्रुतं मया महातेजः श्रुतं मया महातेजः रामेण च महात्मना रामेण च महात्मना सदस्यैः प्राप्य च सदः सदस्यैः प्राप्य च सदः श्रुतास्ते बहवो गुणाः श्रुतास्ते बहवो गुणाः अप्रमेयं तपस्तुभ्यम् अप्रमेयं तवस्तुभ्यम् अप्रमेयं च ते बलम् अप्रमेयं च ते बलम् अप्रमेया गुणाश्चैव अप्रमेया गुणाश्चैव नित्यन्ते कुशिकात्मज नित्यन्ते कुशिकात्मज तृप्तिराश्चर्यभूतानां तृप्तिराश्चर्यभूतानां कथानां नास्ति मे विभो कथानां नास्ति मे विभो कर्मकालो मुनिश्रेष्ठ कर्मकालो मुनिश्रेष्ठ लम्बते रविमण्डलम् लम्पतेरविमण्डलम् गुणा बहुविधाः प्राप्तः तव सन्दर्शनान्मय sorry. Okay, Matra is there. गुणा बहुविधाः प्राप्ताः तव सन्दर्शनान्मया विस्तरेण च वै ब्रह्मन् कीर्त्यमानं महत्तवः श्रुतं मया महातेजः रामेण च महात्मना सदस्यैः प्राप्य च सदः श्रुतास्ते बहवो गुणाः अप्रमेयं तव स्तुभ्यम् अप्रमेयं च ते बलम् अप्रमेया गुणाश्चैव नित्यन्ते कुशिकात्मज तृप्तिराश्चर्यभूतानां कथानां नास्ति मे विभो कर्मकालो मुनिश्रेष्ठ लम्पतेर्विमण्डलम् Manifold benefits have been derived by me through your sight at close quarters, inasmuch as on joining this sacrificial assembly with my counselors today, the story of your many great austerities, as well as an account of your many virtues, has been told at length by Shatananda, has been heard by me. As been told at length by Shatananda, has been heard by me. O highly glorious Brahmana, as well as by the high-souled Sri Rama. Unfathomable is your asceticism, and immeasurable is your strength, and ever incalculable indeed are your excellences, O son of Kushika. I find no I find no satiety in hearing your marvelous stories, O powerful sage. The hour of religious rites to be gone through at the dusk, however, is drawing near. The sun is setting, O jewel among sages. गुणा बहुविधाः प्राप्ताः तव सन्दर्शनान् मया विस्तरेण च वै ब्रह्मन् कीर्त्यमानं महत्तपः श्रुतं मया महातेजः रामेण च महात्मना सदस्यैः प्राप्य च सदः श्रुतास्ते बहवो गुणाः अप्रमेयं तपस्तुभ्यम् अप्रमेयं च ते बलम् अप्रमेया गुणाश्चैव नित्यन्ते कुशिकात्मज तृप्तिराश्चर्यभूतानां कथानां नास्ति मे विभो कर्मकालो मुनिश्रेष्ठ लम्बते रविमण्डलम्. Last 4 verses together. श्वः प्रभाते महातेजः श्वः प्रभाते महातेजः द्रष्टुमर्हसि मां पुनः द्रष्टुमर्हसि मां पुनः स्वागतं जपतां श्रेष्ठ
स्वागतं च पतां श्रेष्ठ मामनुज्ञातुमर्हसि मामनुज्ञातुमर्हसि एवमुक्तो मुनिवरः एवमुक्तो मुनिवरः प्रशस्य पुरुषर्षभम् प्रशस्य पुरुषर्षभम् विससर्जाशु जनकम् विससर्जाशु जनकम् प्रीतमनास्तदा प्रीतमनास्तदा एवमुक्त्वा मुनिश्रेष्ठम् एवमुक्त्वा मुनिश्रेष्ठम् वैदेहो मिथिलाधिपः वैदेहो मिथिलाधिपः प्रदक्षिणम् चकाराशु प्रदक्षिणं चगाराशु सोपाध्यायः स बान्धवः सोपाध्यायः स बान्धवः विश्वामित्रोऽपि धर्मात्मा विश्वामित्रोऽपि धर्मात्मा सह रामः स लक्ष्मणः सह रामः स लक्ष्मणः लक्ष्मणः सह रामः स लक्ष्मणः स्ववासमभिचक्राम सुवासमभिचक्राम पूज्यमानो महात्मभिः पूज्यमानो महात्मभिः ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे आदिकाव्ये बालकाण्डे पञ्चषष्टितमः सर्गः पञ्चषष्टितमः सर्गः हरि ओम् तत्सत् हरि ओम् तत्सत् शुभप्रभाते महातेजः द्रष्टुमर्हसि मां पुनः स्वागतं च पदां श्रेष्ठ मामनुज्ञातुमर्हसि एवमुक्तो मुनिवरः प्रशस्य पुरुषर्षभम् विससर्जाशु जनकं प्रीतमनस्तदा एवमुक्त्वा मुनिश्रेष्ठं वैदेहो मिथिलाधिपः प्रदक्षिणं चगाराशु सोपाध्याय स बान्धवः विश्वामित्रो विधर्मात्मा सह रामः स लक्ष्मणः स्ववासमभिचक्राम पूज्यमानो महात्मभिः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चषष्टितमः सर्गः हरि ओम् तत्सत् Thank you, Rajan. Please continue. Tomorrow morning, O highly glorious sage, be pleased to meet me again. Welcome is your advent to my capital. O jewel among ascetics, kindly grant me leave to depart. Vishwamitra, the foremost of sages, felt delighted in his mind on that occasion when addressed in these words. Extolling Janaka, who was all love, he soon allowed that jewel among men to go. Having addressed Vishwamitra, the foremost of sages, as aforesaid, King Janaka of the Videha dynasty, the ruler of Mithila, along with his family priest and relations, quickly went around him clockwise and departed. Accompanied by Sri Ram and Lakshman, Vishwamitra, whose mind is ever given to piety, retired to his camp, being extolled even as he went by the exalted souls that followed him.
presents the Canto 65, the Balakanda of the glorious Ramayana of Valmiki, the work of a rishi and the oldest epic. श्वः प्रभाते महातेजः द्रष्टुमर्हसि मां पुनः स्वागतं जपतां श्रेष्ठ मामनुज्ञातुमर्हसि एवमुक्तो मुनिवरः प्रशस्य पुरुषर्षभम् विससर्चाशु जनकम् प्रीतं प्रीतमनास्तदा एवमुक्त्वा मुनिश्रेष्ठम् वैदेहो मिथिलाधिपः प्रदक्षिणं चकाराशु सोपाध्यायः स बान्धवः। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चषष्टितमः सर्गः। हरि ओम् तत्सत्। श्री सीतारामचन्द्रार्पणमस्तु। With this immense krupa, we have completed this chapter. Though there is little bit time left, we will not add on the next. I had thought that next chapter is very short, we would conclude, but not so much time is there. If it was at least 10 minutes in hand, we could have started. Never mind, we will end today early and we'll meet next Sunday and complete at least 2 chapters. Om Purnamadah Purnamidam Purnat Purnamudachyate पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् श्री सीतारामचन्द्रार्पणमस्तु। Hari Om everyone. Thank you for joining. Hari Om, Ashaji. Thank you. Hari Om. Thank you, Ashaji. Thank you, Bhajan.